ओम श्री सीतारामचंद्राभ्यां नमः। श्री गुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। तपःस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। अथ सप्तमः सर्गः। तस्यामात्यागुणैरासन्निक्ष्वाकुः सुमहात्मनः मन्त्रज्ञाश्चेङ्गितज्ञाश्च नित्यं प्रियहिते रताः। अष्टौ बभूवुर्वीरस्य तस्यामात्या यशस्विनः शुचयश्चानुरक्ताश्च राजकृत्येषु नित्यशः। दृष्टिर्जयन्तो विजयः सुराष्ट्रो राष्ट्रवर्धनः अकोपो धर्मपालश्च सुमन्त्रश्चाष्टमूर्धवित्। ऋत्विजौ द्वावभिमतौ तस्यास्तां सत्तमौ वसिष्ठो वामदेवश्च मन्त्रिणश्च तथा पडे सुयज्ञोऽप्यथ जाबालिः काश्यपोऽप्यथ गौतमः मार्कण्डेयस्तु दीर्घायुस्तथा कात्यायनो द्विजः। एतैर्ब्रह्मर्षिभिर्नित्यं ऋत्विजस्तस्य पूर्वकाः विद्याविनीता ह्रीमन्तः कुशला नियतेन्द्रियाः। श्रीमन्तश्च महात्मानः शस्त्रज्ञा दृढविक्रमाः कीर्तिमन्तः प्रणिहिताः यथा वचनकारिणः। तेजः क्षमा यशः प्राप्ताः स्मितपूर्वाभिभाषिणः क्रोधात् कामार्थहेतोर्वा न ब्रूयुरनृतं वचः। तेषामविदितं किञ्चित् स्वेषु नास्ति परेषु वा क्रियमाणं कृतं वापि चारेणापि चिकीर्षितं। कुशला व्यवहारेषु सौहृदेषु परीक्षिताः प्राप्तकालं यथा दण्डं धारयेयुः सुतेष्वपि। कोशसंग्रहणे युक्ता बलस्य च परिग्रहे अहितं चापि पुरुषं न हिंस्युरविदूषकं। वीराश्च नियतोत्साहा राजशास्त्रमनुष्ठिताः शुचीनां रक्षितारश्च नित्यं विषयवासिनां। ब्रह्मक्षत्रमहिंसन्तस्ते कोशं समपूडयन् सुतीक्ष्णदण्डाः सम्प्रेक्ष्य पुरुषस्य बलाबलम्। शुचीनामेकबुद्धीनां सर्वेषां सम्प्रजानतां नासीत् पुरे वा राष्ट्रे वा मृषा वादीनरः क्वचित्। क्वचिन्न दुष्टस्तत्रासीत् परदारडतिर्नरः प्रशान्तं सर्वमेवासीद् राष्ट्रं पुरवरं च तत्। सुवाससः सुवेशाश्च ते च सर्वे शुचिव्रताः हितार्थाश्च नरेन्द्रस्य जाग्रतो नयचक्षुषा। गुरोर्गुणगृहीताश्च प्रख्याताश्च पराक्रमैः विदेशेष्वपि विज्ञाताः सर्वतो बुद्धिनिश्चयाः। अभितो गुणवन्तश्च न चासन् गुणवर्जिताः संधिविग्रहतत्त्वज्ञाः प्रकृत्या सम्पदान्विताः। मंत्रसंवरणे शक्ताः सूक्ष्मासु बुद्धिषु नीतिशास्त्रविशेषज्ञाः सततं प्रियवादिनः। ईदृशैस्तैरमात्यैश्च राजा दशरथो नघः उपपन्नो गुणोपेतैरन्वशा सद्वसुन्धराम्। अवेक्ष्यमाणश्चारेण प्रज्ञाधर्मेण रक्षयन् प्रजानां पालनं कुर्वन् न धर्मं परिवर्जयन्। विश्रुतस्त्रिषु लोकेषु वदान्यः सत्यसङ्गरः स तत्र पुरुषव्याघ्रः शशास पृथिवीमिमां। नाध्यगच्छति विशिष्टं वा तुल्यं वा शत्रुमात्मनः मित्रवान्न सामन्तः प्रतापहतकण्टकः। शशास जगद्राजा दिवि देवपतिर्यथा तैर्मन्त्रिभिर्मन्त्रहिते निविष्टैर्वृतोऽनुरक्तैः कुशलैः समर्थैः स्वपार्थिवो दीप्तिमवापयुक्तस्तेजोमयैर्गोभिरिवोदितोऽर्कः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे सप्तमः सर्गः। श्रीरामचन्द्रार्पणमस्तु।